महोदय। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। हरि ओं श्री गुरुभ्यो नमः। हरि ओं। धन्यवादः महोदय। धन्यवादः महोदय। अस्तु, अद्य वयम् एकवारं अभ्यासं कृत्वा तदनन्तरं जुहोत्यादिगणस्य विषये अपि पठिष्यामः। अस्तु, रुकु महोदय, भवती वदति वा? तदनन्तरं श्रीकान्त् महोदय प्रयत्नं करोतु, नो चेदपि चिन्ता मास्तु। तदनन्तरं चैत्रा महोदय अपि। अस्तु महोदय। क्रियापदं किं? रुद् इति अत्र अदादिगणस्य धातुः रुद् धातु। हा, रुद् रोदिति। रोदिति। तत्र तत्र धातोः गुणः भवति, इडागमः अस्ति इति अहं मन्ये। ओके, सम्यक्। अत्र रुद् रु रो इति भवति, गुणकार्यं भवति। तदनन्तरं तत्र इडागमस्य इडागमः अपि भवति रुद्धातौ, अतः रोदिति। रुद् रोदिति। विशेषकार्यं तत् धातोः विषये विशेषकार्यम् इत्युक्ते तत्र इडागमः भवति। अन्येषु धातुषु तादृशं न भवति। स्वप् इति धातौ अपि इडागमः भवति, किन्तु धातुद्वयमेव तादृशं भवति, इडागमः भवति। What is the other dhatu? स्वप्। Swap. Yeah, swapiti. स्वपिति। स्वपिति। Ad atti. श्रीकान्त् महोदय। श्रीकान्त् महोदय, धन्यवादः महोदय। भवान् प्रयत्नं करोति वा? करोति अद्यं let me just understand this thing. I will try. Okay. Yeah, if you want you can just listen and see what is the Chaitra Mahodaya. आं भगिनि, अधुधातु अत्ति इति क्रियापदं भवति, लट्लकार। अत्ति इत्युक्ते टु ईट्। टु ईट्। रोदिति इत्युक्ते रुकु महोदय। Cry. To cry. शिशुः उच्चैः रोदिति। अश्वः गासम् अत्ति, तादृशम्। रोदिति रोदिति। किं महोदय? श्रीकान्त् महोदय किमपि उक्तवान् वा? रोदिति रोदितः रोदन्ति। Is it correct? Is it the Parasmaipadi or what? Yes, Parasmaipadi. Parasmaipadi. Okay. Chaitra Mahodaya किमपि उक्त? The difference between the रुद् and रुध्, अर्थव्यत्यासं किं भवति इति? रुद् रुद् and रुध्। रुदादिगणस्य रुदा। आम्। तत्र नकारः मध्ये भवति किल, रुणद्धि इत्युक्ते तु अब्स्ट्रक्ट् इति अर्थः।
to obstruct. Okay. कार्तिके महोदय जी महोदय नमस्ते यस नमस्ते नमस्ते सो प्रयत्नं कर्तुम् इच्छति वा नो चेत् स्थित्वा पश्यति वा यस अस्तु अस्तु रुकु महोदय वदति महोदय क्रमेण गच्छामः रुकु महोदय तदनन्तरं भवान् तदनन्तरं चैत्रा महोदये स्नापिति स्नाप् नो इडागमः स्नाप् इडागमः विषये स्नाति ओके स्नाति आकारान्त धातौ अदादिगणे विकरणप्रत्ययः नास्ति अदादिगणे अतः मध्ये किमपि न भवति केवलं तिङ् प्रत्ययः तत्र योजनीयम् अतः धातुः योगः तिङ् प्रत्ययः अतः स्नायोगः ति स्नाति स्नाति इत्युक्ते to take a bath स्नानं करोति स्नाति श्रीकान्त् महोदय भवान् प्रयत्नं करोति वा किञ्चित् अत्र यथा रु रो इति भवति उ वो इति भवति तादृशं तत्रापि गुणकार्यं भवति अतः इ ए इति भवति शीति शेते शेते आत्मनेपदिरूपम् अतः शेते शेते शीते शेते शेते ओके शेते शेते इत्युक्ते स्लीपिङ्ग् इति अर्थः शयनं करोति इति अर्थः चैत्र महोदय शेते शेते ब्रवीति इति भवति वा भगिनि ब्रवीति आत्मनेपदीरूपं सुलभः भवति सरलः भवति ब्रूते ब्रवीति इत्यपि सम्यक् एव किन्तु आत्मनेपदीरूपं सरलः भवति वेदेषु अपि आत्मनेपदीरूपाणि एव बहवः दृश्यन्ते अतः अब्रवीत् इत्येव बहूनि परस्मैपदी एव श्रुतवती अहं भगवद्गीतायां बहुत्र ओ सम्यक् सम्यक् अस्तु रुक्मिणी महोदय अधीते अधीते इत्युक्ते पठामि और अध्ययनं करोमि अध्ययनं सम्यक् टु स्टडी ब्रूते इत्युक्ते चैत्र महोदय वदति इति सम्यक् अस्तु श्रीकान्त् महोदय स्तुति अत्र गुणकार्यं भवति स्मरन्तु यथा रुद् रु रो इति भवति तादृशं स्तु उ ओ इति वृद्धिकार्यं भवति क्षम्यताम् अतः स्तौति स्तौति सामान्यतया उकारः गुणकार्यमेव भवति अन्येषु गणेषु किन्तु अदादिगणे उकारस्य वृद्धिः एव भवति अदादिगणे अतः स्तु स्तौ इति भवति तिङ् प्रत्ययः ति योजयित्वा स्तौति इत्युक्ते स्तौति इत्युक्ते टु प्रे
नो चेत् टु प्रेस् द्वयमपि टु प्रेस् स्तुति नो चेत् टु प्रेस् इति एकः अर्थः अस्ति नो चेत् टु प्रे इत्यपि एकः अर्थः अस्ति चैत्रा महोदय जागृति स्नौति जागृति जागर्ति अत्र ऋ स्थाने अर् भवति अतः उ इत्यस्य वृद्धिः भवति ऋ इत्यस्य गुणः एव भवति अतः ऋ स्थाने अर् जागर्ति इत्युक्ते जागर्ति इत्युक्ते अवेकन् टु अवेकन् टु बि वाच्फुल् जागरूक भव सम्यक् रुकु महोदय वेत्ति वेत्ति एकमपि रूपम् अस्ति वेद इति अपि अस्ति तत्र मात्रपुष्पं तत्र वेद इति भवति टु नो टु अण्डर्स्टाण्ड् जानाति इति अर्थः वेत्ति अपि समानमेव अर्थ वेति वेद द्वयमपि टु नो टु अण्डर्स्टाण्ड् जानाति रूपद्वयम् अस्ति ओके रूपद्वयमस्ति श्रीकान्त् महोदय याति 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 इत्युक्ते कमिंग गच्छति याति गच्छति yesterday only we come to know yati krishna yati one poem is there yati small and beautiful poem I don't understand but I will share this poem yati okay ramam yati yati very okay yeah you can share it to me maybe we can discuss about it in the next class yeah okay Bhagavad Gita, there's a shloka, no, Bhagini. Yatu yamam gatarasam. 17th or 18th adhyaya. Oh. सम्यक् जानन्ति सर्वे भगवद्गीता श्लोकम् अहं न सम्यक् जानामि इदानीमेव अहम् आरब्धं कृतवती किन्तु अहमपि पठितव्यं ज्ञातव्यं भगवद्गीता अहम् आदितहृदयं किञ्चित् जानामि अहम् आयुर्वेदशास्त्रमपि पठन्ती अस्मि भगिनी तत्र आयुर्वेदविषये यद्यद् उक्तं सर्वत्र किञ्चित् अन्विष्य स्मरणे स्थापय सम्यक् सम्यक् अस्तु चैत्र महोदय आप धातुः आप्नोति आप्नोति प्राप्नोति प्रा उपसर्ग योजित्वा प्राप्नोति इति भवति किल सो आप्नोति प्राप्नोति द्वयमपि अर्थः समानमेव टु रिसीव् टु अब्टेन् इति अर्थः छि धातु कार्तिक् महोदय भवान् प्रयत्नं कर्तुम् इच्छति चेत् मां सूचयतु अहम् अवकाशं दास्यामि चिनोति चिनोति इत्युक्ते to chooses सम्यक् टु चूस् रुकु महोदय oh my god what is this no vrunoti vrunoti इत्युक्ते vrunoti is to चिनोति कः अर्थः चिनोति is to select or choose vrunoti is to I thought was describe na vrunoti इत्युक्ते to choose एव to choose to choose to select to marry
Rutti? Rutti? That is vivrinoti. Vivrinoti ityukte explanation. Okay. उपसर्ग वियोजयित्वा अर्थः भिन्नः भवति. अस्तु. केवलं वृणोति इत्युक्ते to select, to choose, to finalize, to marry सर्वं. तत्र नत्वं भवति अपि. नत्वं भवति तत्र. ऋकारस्य ऋकारः अस्ति प्रभावः. अतः नत्वमपि तत्र भवति. वृणोति इति. भगिनी वृणोति पदस्य सन्नन्तरूपं कथं भवति? बिकास् विवृणोति देयर इस् द्वित्वं सन्नन्तरूपं विवृणोति एव फॉर वृणोति सन्नन्तरूपम् अहम् इदानीं न स्मरामि. अग्रिमवर्गे अहं पाठयिष्यामि. अग्रिमवर्गः सन्नन्तमेव वयं पठिष्यामः. किमर्थं चेत् तत्र कानिचन सोपानानि सन्ति तत्र. अतः वृ इति चेत् तस्य द्वित्वं भवति. तदनन्तरं कानिचन अभ्यासकार्याणि सन्ति. तत्सर्वं कृत्वा एव वक्तुं शक्नुमः. इदानीम् अहं सन्नन्तरूपं किम् इत्युक्ते अहं न वक्तुं शक्नोमि. अहं तत्र लिखित्वा एव वक्तुं शक्नोमि. वृ धातोः सन्नन्तरूपं विवृणोति इत्येव भवति वा? इट् इस् पासिबल्. एकवारम् अष्टाध्यायी गत्वा वयं पश्यामः तत्र सन्नन्तरूपं किम् इति. पासिबल् इत्येव अहं चिन्तयामि. एकवारं पश्यामः. अत्र क्रयादिगणस्य धातुः स्वादि एव स्वीकुर्मः. सन्नन्ते तस्य रूपं विवरिष्यन्ति. अत्र लृट् लकाररूपं जानन्ति चेत् सन्नन्तरूपं सरलः भवति. इदानीं दृष्ट्वा अहं स्मरामि एकैकं विषयम्. अत्र लृट् लकाररूपं वृ इत्यस्य कर्तरिरूपे लृट् लकाररूपं जानन्ति चेत् तत्र केवलं यकारं त्यक्त्वा तत्र वरिष्यति इति अस्ति किल. तत्र सन्नन्ते यकारं त्यजतु वरिष्यति. तदनन्तरं तत्र वृ तस्य द्वित्वं भवति. कानिचन अभ्यासकार्याणि भवन्ति. अतः तत्र वि इति भवति अन्ते. तस्मिन् विषये अग्रिमवर्गे अहं पाठयिष्यामि. अद्य जुहोत्यादिगणे वयं यदा पठिष्यामः तस्मिन् समये सन्नन्ते अपि तादृशम् अभ्यासकार्याणि एव भवन्ति. किन्तु किञ्चित् भिन्नः विषयः अत्र सन्नन्ते भवति. अतः अग्रिमवर्गे वयम् एतस्मिन् विषये वयं पठिष्यामः. किन्तु लृट् लकाररूपं जानन्ति चेत् किञ्चित् सरलः भवति सन्नन्तरूपाणि. धन्यवादः भगिनि. कुत्र वयं स्वादिगणस्य आप्नोति चिनोति तं वृणोति. अस्तु. कस्याः अवसरः? भवती उक्तवती किल वृणोति. चैत्रमहोदय भवती एव उक्तवती किल? नो चेत् रुकुमहोदय उक्तवती. अस्तु. श्रीकान्त् महोदय. शक्नोति. शक्नोति इत्युक्ते शक्नोति अर्थः कः? शक्नोति अर्थ न भवति. शक्नोति. संस्कृते भाषणं कर्तुं शक्नोति वा? शक्नोति. Yes, can do.
शक्नोति सर्वदा शक्नोति इति क्रियापदं पूर्वं द्वितीया विभक्ति एव भवति कर्तुं शक्नोति वा तादृशं कर्तुम् इति क्रियापदमपि अधिकतया तस्मात् पूर्वं भवति भगिनी एतद् उभयपदी उभयपदी अस्ति खलु एतद् शक्यते इत्यपि अस्ति आत्मनेपदीरूपमपि अस्ति शक्यते आत्मनेपदीरूपं न कर्मणि कर्मणि शक्यते ओ अस्तु मया शक्यते इति अस्तु अश्नाति इति भवति वा अश्नुते अत्र अश् इति आत्मनेपदी अश्नुते न रु न नु अश्नुते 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 इत्युक्ते ashnati to eat in that meaning aposhanam swikaroti अश्नोति अश्नाति टू ईट टू कंज्यूम अश्नुते इत्युक्ते अहमपि विस्मृतवती oh my god tears in the eyes or cry ashru no अश्रूणि टीयर्स् तादृशम् अश्नुते नु अस्ति तत्र रू नकारः अस्ति अश्नुते इत्युक्ते टु हीप् टु पैल् अप् हीप् अश्नुते हीप् टु पैल् अप् इति अर्थः कार्तिक महोदय प्रयत्नं करोति वा कृ धातु करोति करोति रुकु महोदय भवत्याः अवसरः वा yeah sun oh god it is nakaranta न तनादिगणस्य धातुः yeah so उकार एव गणप्रत्ययः विकरणप्रत्ययः तत्र so सनोति तत्र तनादिगणे विकरणप्रत्ययस्य गुणः अपि भवति तदनन्तरम् अत्र धातौ गुणकार्यस्य अवकाशः अस्ति चेत् तत्रापि गुणकार्यं भवति अतः तत्र किमपि गुणकार्यस्य अवकाशः एव नास्ति किन्तु विकरणप्रत्ययस्य गुणकार्यं तत्र भवति अतः ओ इति भवति विकरणप्रत्ययः अतः सन् योगः ओ योगः ति सनोति सनोति इत्युक्ते ददाति इति अर्थः टु गिव् टु डोनेट् सनोति इत्युक्ते ददाति टु गिव् टु डोनेट् इति अर्थः श्रीकान्त महोदय मनुते मन् आत्मनेपदी धातुः अतः मनुते तत्र विकरणप्रत्ययस्य गुणकार्यं न भवति परस्मैपदी धातौ विकरणप्रत्ययस्य गुणकार्यं भवति अतः ओ इति भवति किन्तु मन् इति धातुः आत्मनेपदी धातुः तत्र गुणकार्यं विकरणप्रत्ययस्य गुणकार्यं न भवति अतः नु इत्येव तिष्ठति
ऐ मीन् उ इत्येव तिष्ठति ओ इति न भवति तत्र Mahodaya, the same thing happens in Swadigana api, the Gunakari विषये. स्वादिगणे तनादिगणे तयोः गणयोः तत्र आत्मनेपदी रूपे गुणकार्यं न भवति विकरणप्रत्ययस्य गुणकार्यं न भवति अतः नु इत्येव तिष्ठति स्वादिगणस्य आत्मनेपदी अश् इति धातौ तादृशं तनादिगणे अपि मन् इति धातुः आत्मनेपदी धातुः तत्रापि नु इत्येव तिष्ठति नु नो ओ इति न भवति तत्र तनादिगणे अतः मन उ ते मनुते विकरणप्रत्ययस्य गुणकार्यं मनुते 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 इत्युक्ते अहं चिन्तयामि तादृश अर्थः ऐ अस्यूम् ऐ बिलीव् तादृश अर्थः अपि भवति Bhagini, this manyate doesn't belong to this group. Manyate also. मन्यते अपि कर्मणि पदरूपं कर्मणि कर्मणि शक्यते मन्यते सर्वं कर्मणि अर्थं समानमेव भवति किन्तु कर्मणि रूपं मन्यते मन्यते इति तन् तनोति तनोति to spread इति अर्थः विस्तरणं तनोति तनोति रुद् to spread सूर्यः किरणान् तनोति तादृशार्थः रुद्रि नहीं रुणद्वि रुणद्धि रुणद्धि इत्युक्ते तत्र रुदादिगणे नकारस्य आगमः भवति धातौ तत्र स्वरात् अनन्तरं रुणद्धि इति भवति रुणद्धि इत्युक्ते रुणद्धि इत्युक्ते टु अब्स्ट्रक्ट् इति अर्थः टु अब्स्ट्रक्ट् रुणद्धि टु अब्स्ट्रक्ट् इति अर्थः मधुमिता महोदय भवती प्रयत्नं करोति वा Namaste Bhagini. Sorry I'm late. Just came rushing. So I need a minute to settle down Mhoday. No problem Mhoday. चिन्ता मास्तु कार्तिके महोदय भवान् प्रयत्नं करोति वा I have no idea. I mean, I have no idea about the ganas, but I already know some things that on the basis of that only I'm just speaking so far. Astu, chinta mastu. रुद् रुणद्धि तादृशं बिद् बिनद्वि बिनद्वि बिनत्ति बिनत्ति यदा चिद् चिनत्ति तादृशं भिद् बिनत्ति अत्र रुदादिगणे दकारः अन्ते भवति चेत् दि इति श्रूयते अन्ते अतः बिद् बिनत्ति चिद् चिनत्ति तकारस्य आदेशः भवति सन्धिकार्यमपि भवति आदौ नकारस्य आगमः भवति धातौ स्वरात् अनन्तरम् अत्र बिद् इति धातुः इकारः अत्र स्वरः अस्ति तस्मात् अनन्तरं नकारस्य आगमः भवति अतः बिनद् इति भवति आदौ बिद् बिनद् इति भवति तदनन्तरं तिङ् प्रत्ययः योजयित्वा
ति इति भवति। अत्र दकारः अस्ति बिनद्, तत्र दकारः अस्ति, अतः सन्धिकार्यमपि भवति। अतः तृतीयवर्णः दकारस्य स्थाने प्रथमः वर्णः आदेशः भवति, चर्त्वम् इति सन्धिकार्यं भवति तत्र। अतः बिनद् बिनत् इति भवति। तदनन्तरं तिङ् प्रत्ययः ति योजयित्वा बिनत्ति। अतः बिद् इत्यस्य रूपं भिनत्ति। अस्तु महोदय, किमर्थं रुणद्धि इति शब्दे चर्त्वसन्धिः न भवति? तत्र तृतीयवर्णस्य स्थाने एव भवति किल। ओके ओके। So that is the chaturtha varnah asti datau tasmat takarasya sthane dakarah bhavati. Okay, astu. It's like jastva sandhi. No, not jastva. No. Is it jastva sandhi? No, it's not jastva sandhi. I don't know what for sandhi it is. Anyway, I will look it up. No. अत्र जस्त्वं भवति। ओ जस्त्वमेव। अस्तु, कस्याः अवसरः इदानीं? रुक्मिणी महोदय भवती उक्तवती किल? कार्तिक महोदय अहं पृष्टवती। तदनन्तरं चैत्रा महोदय भवत्याः अवसरः वा? भगिनि योजयति भवति वा? युज् अत्र पाठन अस्ति किल, पश्यतु। रुद् रुणद्धि इति भवति, बिद् बिनत्ति इति भवति, युज् किं भवति? तत्र किञ्चित् भिन्नः सन्धिकार्यं भवति, अतः अन्ते किञ्चित् भिन्नरूपं भवति, किन्तु युज् आदौ नकारस्य आगमः भवति धातौ किल, उकारस्य अनन्तरं नकारस्य आगमः, अतः युज् युनज् इति भवति। तदनन्तरं युनज् योगः ति, तत्र सन्धिकार्यम् अस्ति, अतः युनक्ति इति भवति। युनक्ति। अतः स्मरन्तु, यदा बिद् धातौ दकारः अस्ति, अतः ति इति अन्ते भवति। यदा जकारः अस्ति, तत्र क्ति इति भवति। जकारस्य स्थाने ककारः भवति। ओके, आदेशः। चिद् चिनत्ति, तादृशं युज् युनक्ति, भुज् भुनक्ति। अतः जकारः अस्ति चेत् क्ति इति अन्ते भवति। पैटर्न अस्ति तत्र। युज् इत्युक्ते योजनं, to join. To join, सम्यक्, to bind, to join. चिद् छिद्रन्ति, चिनत्ति। यथा बिद् बिनत्ति, तादृशं चिद् चिनत्ति। ओके, पैटर्न स्मरन्तु। यदा दकारः अस्ति अन्ते भिनत्ति ति इति भवति, तादृशं चिद् चिनत्ति ति इति भवति अन्ते। महोदय, मधुमती महोदय, भवती प्रयत्नं करोति वा? I'll try. Yeah. Bunkti, bunakti, भुनक्ति। युज् युनक्ति, तादृशं भुज् भुनक्ति। अस्तु, पिश्। रुक्मिणी महोदय, भवत्याः अवसरः वा?
न जानामि परन्तु अहं प्रयत्नं करोमि बिष् बिषक् तत्रापि सन्धिकार्येण किञ्चित् भिन्नरूपं भवति। अस्तु that's what I'm saying. बिन् शकारस्य स्थाने कः आदेशः भिनष्टि भिनष्टि फिनष्टि पिनष्टि पिनष्टि ओके पिनष्टि इत्युक्ते पिनष्टि अहं न जानामि टु ग्रैण्ड् पेषणम् पेषणं पिनष्टि टु ग्रैण्ड् इति अर्थः। अतः शकारः अन्तिमे अस्ति चेत् तत्र ष्टुत्वं भवति इति कारणेन सन्धिकारणेन अत्र टकारः अस्ति। लाजिकल् महोदय ष्टुत्वसन्धि। अतः डकारः इत्युक्ते ति जकारः इत्युक्ते क्ति षकारः अस्ति चेत् ष्टि। सन्धिकार्यस्य पुनरावर्तनमपि कुर्मः। महोदय अद् अत्ति भित् भिनक्ति सो I mean अत्र नकारस्य आगमः अस्ति किल। but how can we find out that ad is adadi and bid is rudadi for us to do the combination? अदादि नाम गणस्य नाम एव अदादि अद् धातुः। Okay, ad is fine, but any other dhatu like that, with, for example, with you have to remember bahini kimapi anyah margah atra roopam with tatra latlakara roopam janati chet kinchit uham kartum shaknumah yata with dhatu tasya roopam veti no chet veda iti bhavati किन्तु बिद् इत्युक्ते भिनत्ति इति भवति तत् रूपे भेदः अस्ति लट्लकाररूपे किन्तु केवलं धातु इत्युक्ते स्मर्तव्यमेव किमपि अन्यमार्गः नास्ति। पुनः पुनः अभ्यासं करोतु इति भवती उक्तवती। किन्तु अदादिगणे केचन धातुः एव प्रसिद्धः धातवः तत्र यथा अद् इति धातुः तादृशं विद् इति धातुः अपि प्रसिद्धः धातुः अतः विद् इत्युक्ते अदादिगणस्य एव इति स्मर्तुं शक्नुमः। अस्तु प्री धातुः कस्याः अवसरः इदानीं कः महोदय वदतु महोदय। प्रीणाति प्रीणाति इत्युक्ते टु लव् टु लव् श्रीकान्त् महोदय सम्यक् प्रीणाति इत्युक्ते टु लव् टु प्लीस् तादृश अर्थः। श्रीकान्त् महोदय तत्र नत्वं गृह्णाति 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 प्रीणाति तत्र नत्वं भवति भगिनि तत्र रेपः अस्ति अतः नत्वं भवति अतः नकारः अस्ति। गृह्णाति अपि नत्वं तत्रापि नत्वं भवति एव। अत्र क्रयादिगणे बहवः धातवः सन्ति तत्र सर्वत्र रेपः भवति इति कारणेन नत्वं भवति। भगिनी अत्र रकारस्य ऋकारं कथं भवति अत्र ग्रहति ग्रहति ग्रह गृह्णाति विशेष तत्र विशेषधातुः यथा पृच्छति इति भवति तादृशं ग्रह गृह्णाति इति गृह इति भवति तत्र तत्र किमपि अन्यत् सूत्रस्य कारणेन। अस्तु कस्याः अवसरः इदानीं मधुमती महोदय भवती वदति वा? क्रीणाति क्रीणाति इत्युक्ते टु सेल् आपोसिट्
Oh, to buy. Vikrinati is to Vikrinati is to sell. Krinati itukte to buy. Nya. Grunnati, I pronounce correctly, but what is the meaning? Grunnati? To hold, to catch. To catch, to take. To catch, to hold. Balakah kandukam grunnati. The boy catches the ball. Tadrishartah api bhavati. Catches or no chet to hold. Dvayamapi. Nya. Nya janati. Artha kah? To know. To know. That ubhayapadi dhatuh mahodaya janati. Na iti manye mahodaya. See, na jane, in Uttama Purusha ekavachane, jane api, na janami asti, jane api sadhu rupameva. Na jane. Evam va? Jane va, ubhayapadi rupam va? Many, bahuni gitani, aham na jane. See, vedam na jane, vedyam na jane api eka ekam geetam asti. Dayananda Saraswatyaः रचितं गीतं so vedam na jane, vedyam na jane, mantram na jane, tantram na jane iti sarve panktayः jane. Avahanam na janami tavarchanam. No, janami is the sadhu rupam, but janati. Yeah. महोदय इदानीमेव अहं दृष्टवती उभयपदी एव न्या धातुः उभयपदी जाने इति आत्मनेपदी उत्तमपुरुष एकवचने भवति सो प्रथमपुरुष आत्मनेपदरूपं जानीते जानीते ओके महोदय ज्ञापयति इति रूपम् अस्ति किल ज्ञापि चुरादिगणे भवति ज्ञापयति टु आर्डर् इति अर्थः आज्ञा ज्ञापयति is not to teach or to not to let somebody know. No. क्रयादिगणस्य न्या धातुः एव टु नो इति अर्थः किन्तु चुरादिगणे टु आर्डर् इति अर्थः आज्ञा इति अर्थः सो तत्र निच् प्रयोगरूपं किं न्या धातोः अत्र चुरादिगणे स्वार्थे निच् नो चेत् निजन्तरूपं द्वयमपि समानमेव भवति अर्थे एव भेदः भवति अतः ज्ञापयति एव न क्रयादिगणे ज्ञाधातोः निच् प्रत्ययस्य रूपं किं ज्ञाधातोः ज्ञाधातुः तत्रापि ज्ञापयति इत्येव भवति इत्येव अहं चिन्तयामि ज्ञापयति एव भवति अत्र वयं केवलं प्रसङ्गं किम् इति दृष्ट्वा एव वयं ज्ञातुं शक्नुमः तत्र क्रयादिगणस्य ज्ञापयति इति भवति वा निजन्ते नो चेत् चुरादिगणस्य वा इति यथा धातुरूपमपि न्या न्या इत्येव अस्ति क्रयादिगणे चुरादिगणे तादृशं निजन्तरूपमपि ज्ञापयति इत्येव भवति No, it's not nyapi. No, okay. Nyapi iti nijanta dhatu rupam. Okay. Nyapi इत्येव निजन्त धातुरूपं किन्तु न्या तत्रापि the original the मूलरूपं न्या एव मूलरूपं न्या इत्येव निजन्त धातुः न्यापि okay
So for both the Krayadigana as well as the Ubhayorapi, the Nya for the Rijanta Rupam Nyapi eva. Nyapi eva. Okay. How katham janimah रूपं समानं इति चेत् कथं जानीमः even सम्बन्धं दृष्ट्वा अपि समानमेव कथं जानीमः अभ्यासं नो चेत् धातुपाठे गत्वा तादृशमेव वयं ज्ञातुं शक्नुमः अत्र अर्थः कः अर्थः तत्र सम्यक्तया सम्यक् रीत्या तत्र कः अर्थः भवति इति एव वयं दृष्ट्वा ज्ञातुं शक्नुमः अर्थः डिफरेंट यस दैट्स ट्रू अस्तु बन्द अहं विस्मृतवती कः कस्याः इति बध्नाति बध्नाति इत्युक्ते to bind to tie actually to tie बध्नाति भवति गृहकार्ये यशोदा कृष्णं ज्वा बध्नाति इति आम् to tie इति अर्थः अश्नाति अश्नुते नो न अश् क्रयादिगणस्य धातुः अतः अश्नाति एव भवति नो सो तत्र सो रूपद्वयं नास्ति वा उभयपदी वा न भिन्नः अर्थः तत्र अश्नाति means eat na to eat this is to eat अश्नाति इत्युक्ते to eat भवती उक्तवती there's a difference between अश्नाति and अत्ति सत्यम् अस्तु अदितिः अश्नाति अश्वानः अत्ति अतिथिः अश्नाति गजः अत्ति सम्यक् अस्तु शीघ्रं वदति वा एकनिमिषम् इदानीं कस्य अवसरः वयं क्रमेण गच्छामः इदानीं कस्यः अवसरः मम अवसरः इति अहं मन्ये अस्तु ओके शिशु हि रोदिति महोदय पूर्वस्मिन् स्लैड् एकवारं वा एकनिमिषम् धन्यवादः महोदय अस्तु रुकु महोदय भवती एव उक्तवती किल रोदिति अस्तु अनन्तरं श्रीकान्त् महोदय भवान् वदति वा याम् अश्व आदिति अश्वः घासं अद् धातुः अदादिगणस्य I just forgot. अत्ति चिन्ता मास्तु अश्वः घासं अत्ति घासम् इत्युक्ते ड्रैड् ग्रास् घासः अश्वः घासम् अस्ति घासम् इदानीं कर्म घासं
कर्मपदम् मायणं वेत्ति वेत्ति वेति महोदय अश्वाः घासम् अन्ति अन्तिनि बहुवचन अदन्ति किञ्चित् भिन्नरूपम् अदन्ति अश्वाः घासम् आदन्ति अश्वाः घासम् अदन्ति अस्ति अतः अदन्ति बालः रामायणम् अस्तु इदानीं क्षम्यतां महोदय एकनिमिषं कार्तिके महोदय भवान् प्रयत्नं करोति वा घ्नन्ति अत्र एकवचनमेव अस्ति किल रामः हन्ति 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 बहुवचने घ्नन्ति एकवचने हन्ति एव रामः रावणं हन्ति हन्ति इत्युक्ते मारयति to murder to kill hanan one word is hanan किं महोदय one word is there hanana हननकरण that is लुटन्त रूपं लुटन्त सम्यक् मधुमिता महोदय भवत्याः अवसरः वा वटुः गीताम् अधीते वटुः गीताम् अधीते इदानीं ऋकुमहोदय भवत्याः इति मन्ये कुम्भकर्णः चिरं शेते चिरं शेते sleeps for long time कुम्भकर्णः इदानीं वृक्षाः मम अस्तु भवान् वदतु तदनन्तरं चैत्रा महोदय तदनन्तरं shall I try वृक्षः आसीत् न लट्लकाररूपम् अत्र बहुवचनं वा एकवचनं वा वृक्षाः इति अस्ति आसन् वृक्षः अस्ति लङ् रूपं मास्तु केवलं लट्लकाररूपं वदतु एकवचनरूपं किम् अस् इत्यस्य वृक्षः सन्ति वृक्षाः सन्ति वृक्षः अस्ति करेक्ट हन्ति हनुमान् राक्षसान् हन्ति पुत्रः इतिहासं वेत्ति वेत्ति वेद किमपि सम्यक् कार्तिके महोदय वृद्धा देवं स्तुवन्ति न अत्र स्तु धातुः वृद्धा स्तौति स्तौति अत्र वृद्धिकार्यं भवति अदादिगणे वृद्धिकार्यं भवति उकारान्त धातौ अतः स्तौति महोदय just a minute आसन वृक्षः आसन is it also correct na आसन वृक्षाः आसन् आसन वृक्षः आसीत् वृक्षाः आसन्
परन्तु लङ् लकाररूपं तद् लङ् लकाररूपं तद् लङ् लकाररूपम्। अस्तु, इदानीं जुहोत्यादिगणः तृतीयः गणः। तत्र केवलं 26 धातवः सन्ति। जुहोत्यादिगणे ओन्ली 26 धातुस् आर् देयर्, 26 धातवः एव। तत्र एकं मुख्यं कार्यं भवति। किम् इत्युक्ते द्वित्वम्। द्वित्वम् इत्युक्ते द्विवारं भवति। कः द्विवारं भवति? धातुः द्विवारं भवति। अत्र जुहोत्यादिगणस्य विकरणप्रत्ययः अपि शप् एव, किन्तु तस्य अपि लोपः भवति। यथा अदादिगणे शप् इति विकरणप्रत्ययस्य लोपः भवति, तादृशं जुहोत्यादिगणे अपि शप् इति विकरणप्रत्ययस्य लोपः भवति। अत्र उदाहरणार्थं हु धातुः स्वीकुर्मः। तत्र हु इति अस्ति, विकरणप्रत्ययः अकारः आसीत्, तदनन्तरम् अत्र किमपि सूत्रम् अस्ति, तस्य कारणेन अकारस्य लोपः भवति। अतः अकारः गच्छति, अपगच्छति, इट् वेनिशस्। अतः केवलं हु ति इति एव अस्ति, तत्र अवशिष्यते। अतः हु ति इति भवति। अत्र जुहोत्यादिगणे आदौ प्रथमसोपानं किम् इत्युक्ते धातोः द्वित्वं भवति। धातोः द्विवारं भवति। श्लौ इति सूत्रं, तस्य कारणेन तत्र धातोः द्वित्वं भवति। अतः बस् इति धातुः बस् भस् इति द्विवारं भवति। तदनन्तरं तादृशं भी इति धातुः अस्ति चेत् भी भी इति द्विवारं भवति। पूर्वोऽभ्यासः इत्युक्ते अत्र द्वित्वं कृत्वा धातुः द्वयमस्ति। तत्र बस् भस् तादृशं भी भी इति धातुद्वयमस्ति। अत्र प्रथमः अवयवः, द फस्ट् पार्ट्, बस्, द फस्ट् धातु, तस्य नाम अभ्यासः। अभ्यासः इति प्रथमः अवयवः नाम अभ्यासः। द फस्ट् पार्ट् इस् कॉल्ड् अभ्यासः। उभेभ्यस्तम् इति सूत्रं, तस्य कारणेन उभे अभ्यस्तम्। उभे इत्युक्ते बोत्, द्वयमपि समुदाय, टू धातुस् पुट् टुगेदर्, अभ्यस्तम्। प्रथमः अवयवः नाम अभ्यासः, धातुद्वयमपि मिलित्वा अभ्यस्तम् इति उच्यते। तत्र आदौ अभ्यासः विषये पश्यामः। किमर्थं चेत् तत्र अभ्यासः, द फस्ट् धातु, तत्र एव कानिचन कार्याणि भवन्ति। अतः सर्वाणि कार्याणि आदौ अभ्यासे भवति। अभ्यासः इत्युक्ते प्रथमः अवयवः, द फस्ट् पार्ट्, द फस्ट् धातु। हलादिशेषः इति भवति। हल् आदिः शेषः इत्युक्ते अभ्यासस्य केवलं प्रथमस्थाने विद्यमानः हल् वर्णः अवशिष्यते, अन्यानि हल् वर्णानि लुप्यन्ते। इत्युक्ते अत्र बस्, तत्र पश्यतु, तत्र किं भवति इत्युक्ते भकारः, केवलं भकारः अवशिष्यते, सकारस्य लोपः भवति। प्रथमः हल् वर्णः अवशिष्यते, तदनन्तरं सकारः इति द्वितीयः हल् वर्णः अपि अस्ति, किन्तु तस्य लोपः भवति। किमर्थं चेत् हलादिशेषः इति सूत्रेण। तत्र प्रथमः स्वरः अपि अवशिष्यते, किन्तु सूत्रे नास्ति। सूत्रे केवलं हल् वर्णस्य विषये एव अस्ति, हल् आदिः शेषः इति। किन्तु अस्माभिः अवगन्तव्यं, तत्र स्वरस्य बाधकं किमपि नास्ति, अतः स्वरः अपि तत्र अवशिष्यते।
तदपि तत्र तिष्ठति इति अस्माभिः अवगन्तव्यम्। अतः प्रथमः हल् वर्णः अपि अवशिष्यते, प्रथमः स्वरः अपि तत्र अवशिष्यते, अतः भकारः तत्र तिष्ठति, सकारस्य लोपः भवति। झन् झन् तत्रापि तादृशमेव, तत्र प्रथमः हल् वर्णः जकारः अस्ति, प्रथमः स्वरः अकारः अस्ति, अतः केवलं जकारः शिष्यते, नकारस्य लोपः भवति, अतः जन्। इदानीं स्मरन्तु, द्वितीयभागस्य विषये चिन्ता मास्तु। सर्वाणि कार्याणि प्रथम अवयवे एव भवति, अतः केवलं प्रथमः एव अभ्यासः इति उच्यते। तत्र एव सर्वाणि कार्याणि भवन्ति, अभ्यासकार्याणि सर्वमपि तत्र प्रथमधातौ एव भवति। अतः द्वितीयधातौ विषये चिन्ता मास्तु, धातोः विषये चिन्ता मास्तु। अभ्यासे किं भवति इत्येव पश्यन्तु सर्वे। अतः प्रथमः अभ्यासकार्यं किम् इत्युक्ते हलादिशेषः। हलादिशेषः इति सूत्रेण प्रथमः हल् वर्णः, प्रथमः स्वरः एव तत्र तिष्ठति। अन्ये हल् वर्णाः सन्ति चेत् तत्सर्वं लुप्यन्ते। भस् इत्युक्ते टु फ्रैटन्, जन् इत्युक्ते टु क्रियेट्, टु मेक् इति अर्थः। सो प्रथमसोपानं हलादिशेषः। आदौ द्वित्वं करणीयं, धातोः द्वित्वं, तदनन्तरं प्रथमसोपानम् इत्युक्ते हलादिशेषः। अभ्यासकार्ये प्रथमसोपानं हलादिशेषः। द्वितीयसोपानं ह्रस्वः। ह्रस्वः इत्युक्ते अभ्यासस्य ह्रस्वः स्यात्। तत्र दा इति धातुः अस्ति, तत्र हलादिशेषः इत्यस्य अवकाशः एव नास्ति, एकः एव हल् वर्णः दकारः एव अस्ति अत्र, अतः हलादिशेषः इति विषये चिन्ता मास्तु। तदनन्तरं द्वितीयसोपानं ह्रस्वः। ह्रस्वः इत्युक्ते तत्र दीर्घः स्वरः अस्ति चेत् तस्य ह्रस्वः भवति, अतः दा इति धातुः द इति भवति, अ इति भवति। अतः स्वरस्य विषये एतत् सूत्रं, ह्रस्वः इति सूत्रं स्वरस्य विषये। अतः आकारान्तः अस्ति चेत् अ इति भवति, ईकारान्तः अस्ति चेत् इ इति भवति, ऊकारान्तः अस्ति चेत् उ इति भवति। अतः स्वरस्य विषये ह्रस्वः। तत्रापि भी इति अस्ति, हलादिशेषः तस्य अवसरः नास्ति। किमर्थं चेत् तत्र एकः एव हल् वर्णः, अतः किमपि तस्य अवकाशः नास्ति, तस्य सूत्रस्य अवकाशः नास्ति। अत्र ह्रस्वः इत्यनेन बि इति भवति। अतः प्रथमसोपानं हलादिशेषः अवकाशः अस्ति चेत् भवति, द्वितीयसोपानं ह्रस्वः, तत्रापि अवकाशः अस्ति चेत् तदपि भवति। अभ्यासकार्यं, तृतीय अभ्यासकार्यं कुहोश्चुः। कुहोश्चुः, कुहोः चुः। अभ्यासस्य क वर्गः हकारः, क वर्गः अस्ति चेत्, हकारवर्णः अस्ति चेत् तयोः स्थाने, तेषां स्थाने क वर्गः, अतः क वर्गस्य चत्वारः वर्णाः अपि, तदनन्तरं हकारः, तेषां स्थाने च वर्गादेशः भवति। एक्चुअली क वर्गः इत्युक्ते पञ्चमः अपि भवति एव, पञ्चवर्णाः अपि, अनुनासिकवर्णः अपि तत्र भवति एव। अतः क वर्गस्य स्थाने च वर्गः आदेशः भवति कुहोश्चुः इति सूत्रेण। कु इत्युक्ते क वर्गः इति अर्थः, हकारः हकारः इति अर्थः। क वर्गः अस्ति चेत् तस्मिन् स्थाने च वर्गस्य आदेशः भवति क्रमेण। हकारः अस्ति चेत् तत्र झकारस्य आदेशः भवति। अत्र जकारः
किमर्थम् इत्युक्ते सामान्यतया उच्यते तत्र हकारः वर्गीयचतुर्थवर्णाः एव तस्य सवर्णः इति उच्यन्ते। अत्र वयं च वर्गस्य आदेशः भवति इत्यनेन च वर्गस्य चतुर्थवर्णः हकारस्य स्थाने आदेशः भवति। तत्र उच्चारणस्थानं, बाह्यप्रयत्नम्, अन्तःप्रयत्नम् एतत् सर्वं समानं कुत्र अस्ति इति पश्यामः चेत् हकारवर्णस्य वर्गीयचतुर्थवर्णः तयोः एव समानः भवति। अतः हकारस्य स्थाने झकारः च वर्गस्य चतुर्थवर्णः आदेशः भवति। उदाहरणार्थं कि कि इति अस्ति। तत्र आदौ वयं सोपानं तत्र स्मृत्वा वयं कुर्मः। आदौ द्वित्वं भवति, अतः कि इति धातुः द्विवारं भवति। तदनन्तरं हलादिशेषः तस्य अवकाशः नास्ति। किमर्थं चेत् क इति एकः हल्वर्णः एव तत्र अस्ति। हल्वर्णः द्वयं नो चेत् त्रयः अस्ति चेदेव हलादिशेषः इत्यस्य अवकाशः अस्ति। केवलम् एकः एव हल्वर्णः अस्ति चेत् तत्र तस्य सूत्रस्य प्रयोगः एव नास्ति। तदनन्तरं ह्रस्वः, तत्र दीर्घ स्वरः एव नास्ति, ह्रस्वः एव अस्ति, अतः तस्य सूत्रस्य प्रयोगः अपि तत्र नास्ति। किन्तु क अस्ति, क वर्गः अस्ति। यदा धातोः क वर्गः दृश्यते चेत् तत्र झटिति चकारस्य आदेशः भवति। क इति प्रथमः वर्णः, तस्य सामान्यवर्णः चकारः प्रथमः वर्णः, अतः क स्थाने च आदेशः भवति। अतः कि ची इति भवति। ची कि। तादृशं तत्र हु आदौ द्वित्वं भवति। हलादिशेषः स्वरः इत्यस्य अवकाशः नास्ति। ह स्थाने झकारः आदेशः भवति, अतः झु हु इति भवति। अतः एतावता हलादिशेषः, ह्रस्वः, कुहोश्चुः त्रीणि सूत्राणि। महोदय, कुहोश्चुः इति सूत्रं लिट्लकारे अपि applicable. द्वित्वकार्यमेव लिट्लकारे अपि भवति, सन्नन्ते अपि भवति। अतः वदतु। कुहोश्चुः इति सूत्रम् इस् प्रयुज्यते सर्वे। आम्, तस्य अवकाशः अस्ति चेत् तस्य प्रयोगः अपि भवति एव। अतः कि इत्युक्ते टु नो, टु अण्डर्स्टाण्ड्, जानाति इति अर्थः। हु इत्युक्ते टु साक्रिफैस्, टु कन्स्यूम् इत्यर्थः। अभ्यासकार्यं, चतुर्थः अभ्यासकार्यम् अभ्यासे चर्च। अभ्यासे चर् चर् इत्युक्ते चर्वर्णाः। अत्र अनुवृत्तिसूत्रमपि अस्ति। अनुवृत्ति इत्युक्ते कण्टिन्यूयेशन्। जलां जश् इति आदौ भवति, तदनन्तरम् अभ्यासे चर् इति अपि भवति। अभ्यासे अतः जलां, चरः, जशः च स्युः। माहेश्वरसूत्राणि पश्यामः। तत्र जल् वर्णाः इत्युक्ते सर्वे वर्णाः सर्वेषु वर्गेषु भवति जल् वर्णाः। अत्र पश्यतु, झ, भ, ग, ड, ध, ज, ब, ग, ड, द, ख, प, छ, ठ, त, च, ट, त, क, प, श, स, हल्। अत्र ये सर्वे जल् वर्णाः, सर्वे अपि जल् वर्णाः। झल् वर्णाः इत्युक्ते सर्वेषु वर्गेषु चत्वारः वर्णाः भवन्ति। केवलं पञ्चमः वर्णः एव न भवति तत्र। तत् त्यक्त्वा अन्ये वर्णाः सर्वेषु वर्गेषु भवन्ति। तदनन्तरं श, श, स अपि भवति।
किन्तु श श स इति विषये इदानीं चिन्ता मास्तु, केवलं जानन्तु जल् वर्णेषु तदपि अस्ति इति। तत्र किं भवति, जल् वर्णेषु अभ्यासकार्ये चरः जशः, चर् वर्णाः इत्युक्ते अत्र पश्यतु, चर् इत्युक्ते किं, च ट त क प श श स तावदेव। किन्तु श श स इति मास्तु, केवलं वयं च ट त क प तदेव स्वीकुर्मः। इत्युक्ते प्रथमः वर्णः, सर्वेषु वर्गेषु प्रथमः वर्णः एव क च ट त प। चर् वर्णाः इत्युक्ते तत्र प्रथम वर्णः, सर्वेषु वर्गेषु प्रथमः वर्णः। जश् इत्युक्ते ज ब ग ड दश, तृतीयवर्णः, सर्वेषु वर्गेषु तृतीयवर्णः। अत्र सर्वेषु वर्गेषु प्रथमः वर्णः, तृतीयः वर्णः अल्पप्राणवर्णः, अल्पप्राणवर्णाः। द्वितीयः वर्णः सर्वेषु वर्गेषु, तादृशं चतुर्थः वर्णः महाप्राणाः। अतः अत्र किं करणीयम् इत्युक्ते, महाप्राणवर्णः अस्ति चेत् अल्पप्राणवर्णः तस्मिन् स्थाने आदेशः भवति। यथा वयम् अच् वर्णः अस्ति चेत् वयं किं कुर्मः, दीर्घः अस्ति चेत् तस्य ह्रस्वः भवति। तादृशं हल् वर्णाः सन्ति चेत्, व्यञ्जनं तत्र व्यञ्जनानि वर्णाः सन्ति चेत् महाप्राणवर्णस्य स्थाने अल्पप्राणवर्णः आदेशः भवति। अतः अच् इत्युक्ते ह्रस्वः इति सूत्रं, हल् वर्णाः इत्युक्ते अभ्यासे चर्च इति सूत्रं तत्र प्रयोक्तव्यम्। उदाहरणं पश्यामः, हु इति अस्ति, अत्र हकारस्य स्थाने जकारः, कुहोश्चुः इति सूत्रेण हकारस्य स्थाने झकारः आदेशः भवति। जकारः महाप्राणवर्णः, चतुर्थः वर्णः, अतः तस्मिन् स्थाने तृतीयवर्णः आदेशः भवति, जश् वर्णः आदेशः भवति। अतः जकारस्य स्थाने जु भवति, आदेशः भवति, अतः जुहु। एतस्य गणस्य नाम एव जुहोत्यादिगण। सो जुहु एव अनन्तरं जुहो इति भवति, तदनन्तरं तिङ् प्रत्ययं योजयित्वा जुहोति इति भवति। अतः एतादृशं चत्वारः कार्याणि, अभ्यासकार्याणि सन्ति। एते कार्याणि सन्नन्ते अपि भवति। अतः क्षम्यतां महोदय, उकारस्य ओकारादेशः, इस् दट् लैक् द गुणकार्य? नो, गुणकार्य, अग्रिमसोमानम्। इदानीं वयं केवलम् अभ्यासविषये, अभ्यासे प्रथमधातौ एव एतानि कार्याणि सर्वाणि भवन्ति। अस्तु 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 महोदय। अतः द्वितीय अवयवः तत्र एव तिष्ठति, तदनन्तरं वयं पश्यामः, तत्र एव गुणकार्यं भवति। अभ्यासे एतानि कार्याणि सन्ति। अतः महाप्राणवर्णस्य स्थाने अल्पप्राणवर्णः आदेशः भवति। तत्र आदौ हु इति धातुः, तस्य द्वित्वं भवति। तदनन्तरं हलादिशेषः ह्रस्वः इत्यस्य अवकाशः नास्ति, अतः कुहोश्चुः तस्य सूत्रस्य अवकाशः अस्ति, अतः एव हकारस्य स्थाने झकारः आदेशः भवति। तदनन्तरम् अभ्यासे चर्च इति सूत्रेण चतुर्थवर्णः तत्र अस्ति चेत् तृतीयवर्णः आदेशः भवति। तत्र द्वितीयवर्णः अस्ति चेत् प्रथमः वर्णः आदेशः भवति। स्मरन्तु, दट् इक्वेशन् इस् देर्। 4 लेटर् 4 अस्ति चेत् थर्ड लेटर् भवति, लेटर् 2 अस्ति चेत् लेटर् 1 अत्र आदेशः भवति। अतः तृतीयवर्णः चतुर्थवर्णस्य स्थाने आदेशः भवति। तादृशं द्वितीयवर्णस्य स्थाने प्रथमः वर्णः आदेशः भवति। अभ्यासे चर्च इत्युक्ते तदेव।
अत्र भ्री बि इति धातुः तस्य द्वित्वं भवति, अतः ह्रस्वः अपि तत्र ह्रस्वः इति सूत्रं भवति। किमर्थं चेत् तत्र स्वरः दीर्घः अस्ति, अतः तस्य ह्रस्वः भवति। अभ्यासे चर्च इत्यनेन तत्र बकारः चतुर्थवर्णः, अतः तृतीयवर्णः आदेशः भवति, जश् भवति तत्र। अत्र बकारस्य स्थाने बकारः, अत्र पश्यतु बकारः चतुर्थः वर्णः, तस्य स्थाने बकारः आदेशः भवति। महाप्राणवर्णः बकारः, तस्मिन् स्थाने अल्पप्राणवर्णः बकारः आदेशः भवति। अतः ये चत्वारः एव सामान्य अभ्यासकार्याणि। अत्र उदाहरणार्थम् अहं काद् इति धातुः स्वीकृतवती। किमर्थं काद् इति धातुः इत्युक्ते वादिगणस्य धातुः एव काद् इति धातुः, ज्योत्यादिगणस्य नास्ति। किन्तु सन्नन्ते सर्वेषु धातुषु अभ्यासकार्याणि भवन्ति, एतादृशमेव तत्रापि भवन्ति। अतः एव अहं काद् इति धातुं स्वीकृतवती। अत्र काद् इति धातुः आदौ द्वित्वं भवति, खाद् खाद् इति। अस्माभिः केचनानि कार्याणि तत्र कर्तव्यम्। अत्र अभ्यासे प्रथमः अवयवः एव अभ्यासः, अभ्यासे एव कार्याणि भवन्ति, चत्वारि कार्याणि तत्र भवन्ति। आदौ हलादिशेषः, अत्र काद् तत्र ककारः अस्ति, आकारः अस्ति, दकारः अपि अस्ति, हल् वर्णः द्वयमस्ति तत्र। अतः प्रथमः हल् वर्णः ककारः स्वीकुर्मः, प्रथमः स्वरः आकारः स्वीकुर्मः, अतः काद्। तदनन्तरं तत्र आकारान्तः अस्ति, स्वरस्य दीर्घः अस्ति, तस्य ह्रस्वः भवति, अतः क इति भवति। तदनन्तरं तस्य का वर्णः अस्ति, अतः कुहोश्चुः इत्यस्य प्रयोगः अपि तत्र भवति। कुहोश्चुः इत्यनेन ककारस्य स्थाने चकारादेशः भवति, अतः का वर्गस्य द्वितीयवर्णः तादृशं तत्र च वर्गस्य द्वितीयवर्णः चकारः आदेशः भवति, ककारस्य स्थाने चकारः। तदनन्तरं किं भवति, अभ्यासे चर्च। अत्र चकारः इति चतुर्थः क्षम्यतां द्वितीयः वर्णः, अतः तस्मिन् स्थाने प्रथमः वर्णः आदेशः भवति। महाप्राणवर्णः चकारस्य स्थाने अल्पप्राणवर्णः प्रथमः वर्णः आदेशः भवति, अतः च इति भवति, चकाद् इत्येव तस्य रूपम्। सन्नन्ते चिकाद् इति भवति, तत्र अनन्तरं वयं पश्यामः। किन्तु एतादृशम् एतानि सोपानि एव सन्नन्ते अपि भवति सर्वेषु धातुषु। सामान्य अभ्यासकार्याणि ये सर्वे। एतादृशं यङ् इति अन्यतमः प्रत्ययः अस्ति सनन्ते सनादि प्रकरणे। तत्र यथा निच् प्रत्ययः अस्ति, सन् प्रत्ययः अस्ति, तादृशं यङ् इत्यपि एकः प्रत्ययः अस्ति। यथा सन्नन्ते द्वित्वं भवति तादृशं यङ् तत्रापि द्वित्वं भवति, लिट्लकारे अपि द्वित्वं भवति। किन्तु लिट्लकारे किञ्चित् अन्यकार्याणि अपि भवन्ति, अतः इदानीं तस्मिन् विषये चिन्ता मास्तु, केवलं जानन्तु द्वित्वम् इति कार्यं लिट्लकारे भवति, सन्नन्ते भवति, यङ् तत्रापि भवति, सर्वेषु धातुषु सन्नन्ते भवति इति। अतः एव अहं काद् इति धातुं स्वीकृतवती, एतादृशमेव सन्नन्ते अपि भवति इति। अस्तु, किमपि संशयः अस्ति वा एतावता? महोदय, किमर्थम् इति लेखनीयं? का वा का किमर्थं का इति? काद् अनन्तरम् आ अस्ति किल? What is that? ओ तद् वा, तद् विकरणप्रत्यय, तस्मिन् विषये चिन्ता मास्तु इदानीं।
तत् विकरणप्रत्ययः कार् इति धातुः भ्वादिगणस्य धातुः एव किल, अतः अहं विकरणप्रत्ययः अकारः तत्र योजितवती। तस्मिन् विषये चिन्ता मास्तु, केवलं तत्र अभ्यासकार्यं प्रथम भागे एव भवति, तत्र एव 4 कार्याणि भवन्ति, हलादिशेषः, ह्रस्वः, कुहोश्चुः, अभ्यासे चर्च इति। In Juhotyadi also विकर्ण प्रत्ययः अकारः अस्ति किल? जुहोत्यादिगणे नास्ति, तस्य लोपः भवति। यथा अदादिगणे तस्य लोपः भवति, तादृशम् अत्रापि लोपः भवति। किन्तु तत्र जुहोत्यादिगणे श्लौ इति एकं सूत्रम् अस्ति, तस्मिन् कारणेन एव तस्य कारणेन एव तत्र द्वित्वं भवति आदौ श्लौ इति सूत्रेण। अतः स्मरन्तु, अभ्यासे दीर्घवर्णः न दृश्यते, महाप्राणवर्णः न दृश्यते। दीर्घवर्णः ह्रस्वः भवति, तादृशं महाप्राणवर्णः अल्पप्राणवर्णः भवति इति स्मरन्तु। अभ्यासस्य अवकाशः नास्ति वा? अस्तु, किमपि संशयः अस्ति वा? किमपि संशयः? अभ्यासकार्यम् अहं गृहपाठमेव दास्यामि, गृहपाठं तत्र दास्यामि अहं। पुनरेकवारं वयं मम कृते पुनरेकवारं पुनरावर्तनं करणीयम्। आदौ द्वित्वं भवति, तदनन्तरं चेक् बाक्स्, एतादृशं 4 चेक् बाक्स् तत्र भवति। हलादिशेषः इत्यस्य अवकाशः अस्ति वा? हलादिशेषः कदा भवति? यदा व्यञ्जनं द्वयम् अस्ति चेत्, नो चेत् 3 व्यञ्जनानि वर्णानि अस्ति चेत् भवति। किन्तु एकः एव हल् वर्णः अस्ति चेत् तस्य प्रयोक्तव्यम् एव न आवश्यकम्। तादृशं ह्रस्वः, तत्र अच् वर्णः दीर्घः अस्ति चेदेव तस्य ह्रस्वः भवति। दीर्घः ह्रस्वः अच् वर्णः नास्ति चेत्, दीर्घः स्वरः नास्ति चेत् तस्य अवकाशः अपि नास्ति। कुहोश्चुकु केवलं कावर्गीयवर्णः तत्र भवति चेत्, हलन्त धातौ प्रथमः वर्णः हलन्तवर्णः कावर्गीयवर्णः अस्ति चेदेव, नो चेत् हकारः अस्ति चेदेव एतस्य सूत्रस्य अवकाशः अपि अस्ति, नो चेत् तस्य अवकाशः अपि नास्ति तत्र। अभ्यासे चर्च, तत्रापि चतुर्थवर्णः अस्ति चेत् तस्य स्थाने तृतीयवर्णः आदेशः भवति। तादृशं द्वितीयवर्णः अस्ति चेत् प्रथमः वर्णः आदेशः भवति। अतः तत्र महाप्राणवर्णः अस्ति वा इति पश्यन्तु। महाप्राणवर्णः नास्ति चेत् तस्य अवकाशः अपि तत्र नास्ति अभ्यासे चर्च। अतः एतत् सम्यक् अवगच्छन्तु। किमर्थं चेत् अग्रिमवर्गे सन्नन्ते अपि एतानि सोपानि भवन्ति। अतः अहं गृहपाठे दास्यामि, सम्यक् अभ्यासं कृत्वा स्मर्तुं शक्नुमः। चैत्रा महोदय, द्विकर्मकः धातुः अग्रिमवर्गे एव अहं पाठिष्यामि। अहं स्लैड् कृतवती, किन्तु समयः नास्ति इति कारणेन अहं न कृतवती। अस्तु, इदानीम् अभ्यासरूपेण वयम् इदानीं समयः नास्ति, अतः गृहपाठमेव अहं दास्यामि, तत्र सर्वे कुर्वन्तु। Any shortcut to not shortcut, any route to find out which dhatus are in Atmanepadi and Parasmepadi, other than looking into the Kriyapada Rupam, without looking into the Kriyapada Rupam, how do we know that this dhatu is in this Atmanepadi va Parasmepadi va katham jnatum shakyate tatra? अत्र धातुपाठे गत्वा ज्ञातुम् इच्छति वा, नो चेत् धातुपाठं न दृष्ट्वा वा? धातुपाठं न दृष्ट्वा, विना दृष्ट्वा अभ्यासं कृत्वा एव ज्ञातुं शक्नुमः।
किमपि अन्यः मार्गः नास्ति। अस्तु। अस्तु, प्रार्थनाश्लोकम् उक्त्वा वयं स्थगयामः। वदति वा? अस्तु महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्री गुरुभ्यो नमः। हरिः ओम्। धन्यवादः भगिनी। धन्यवादः। बहूनि सोपानानि स्मर्तव्यानि। एकवारं द्विवारं कृत्वा आगच्छति भगिनी। परन्तु अवगतं महोदय, सिम्पल् एव, परन्तु we just have to, it's like it's a computer binary, looking, you have to say this or that kind. किन्तु अभ्यासं कृत्वा आगच्छति। तत्र केवलं द्वित्वं भवति, तदनन्तरं चत्वारि सोपानानि एव सन्ति। तत्रापि सर्वेषु धातुषु 4 सोपानानि न भवति एव। एकमेकं सूत्रं वयं तत्र भवति वा, तस्य प्रयोगः तत्र भवति वा इति द्रष्टव्यं। तदनन्तरं रूपं किं सिद्ध्यति इति वयं ज्ञातुं शक्नुमः। But fascinating. And all of this, he did this, so many years ago, thousands of years ago. Fascinating. I'm just awestruck. His brilliance. अस्तु महोदय।